नमस्कार। ओम गम गणपते नमः। ओम गुं गुरुभ्यो नमः। आज हम देवी अथर्वशीष का पाठ करेंगे। आज मंगलवार है और अश्विनी नक्षत्र है। इस दिन देवी अथर्वशीष के किए हुए पाठ का करोड़ों गुना फल मिलता है। इसका महत्व जो शास्त्रों में बताया गया है, वेदों के अथर्ववेद का यह एक अत्यंत पवित्र और रहस्यमयी भाग है। यह माँ भगवती का अद्वितीय स्वरूप, शक्ति और सर्वव्यापकता को प्रकट करता है। इसका पाठ साधक को आत्मबोध, शक्ति, सिद्धि और परम शांति की ओर ले जाता है। रात्रि संध्या में किया हुआ इसका पाठ साधक को वाक सिद्धि प्रदान करता है। देवी अथर्वशीष का नियमित पाठ भय, रोग, दरिद्रता, नकारात्मक शक्तियों से रक्षा करता है। साधक के आत्मिक तेज और आभा मंडल को शक्तिशाली बनाता है। कुंडलिनी जागरण में सहायक होता है। त्रिपुरा, ललिता माँ, दुर्गा या श्री विद्या साधना में यह अत्यंत प्रभावी माना जाता है। इसका सायंकाल में अध्ययन दिन में किए हुए पापों का नाश करता है। प्रातः काल में अध्ययन करने वाला रात्रि में किए हुए पापों का नाश करता है और दोनों समय अध्ययन करने वाला निष्पाप होता है। मध्य रात्रि में, जैसा पहले बताया था, तुरीय संध्या के समय जप करने से वाक सिद्धि प्राप्त होती है। नई प्रतिमा पर जप करने से देवता सानिध्य प्राप्त होता है। प्राण प्रतिष्ठा के समय जप करने से प्राणों की प्रतिष्ठा होती है। भौमाश्विनी योग में महादेवी की सन्निधि में जप करने से महामृत्यु से साधक तर जाता है। जो इस प्रकार जानता है वह महामृत्यु से तर जाता है। अतः आज हम चंडी ध्वज चैनल में देवी अथर्वशीष का पाठ करेंगे। नमः चंडिकाय। ओम श्री गणेशाय नमः। श्री सरस्वत्यै नमः। श्री गुरुभ्यो नमः। श्री वेदपुरुषाय नमः। श्रीमद्योगीश्वरयाज्ञवल्क्याय नमः। श्री महाकाली महालक्ष्मी महासरस्वती भगवती राजराजेश्वरी महादुर्गा देव्यै नमो नमः। आंखों में जल लगा लीजिए। नेत्राभ्यामुदकोपस्परशः पवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं दवाह्याभ्यन्तरशुचिः सर्वं शुचिः। आचमनम्। आचमन कीजिए सब लोग। ओम आत्मतत्त्वं शोधयामि नमः स्वाहा। विद्यातत्त्वं शोधयामि नमः स्वाहा। शिवतत्त्वं शोधयामि नमः स्वाहा। सर्वतत्त्वं शोधयामि नमः स्वाहा। हस्तौ प्रक्षाल्य मूल मंत्र से प्राणायाम कर ले। आपो ज्योतिरसोमृतम ब्रह्म भूवर्भुवस्वरोम। हाथ में जल रख लीजिए। तिथिर् विष्णुस्तथा वारो नक्षत्रं विष्णुरेव च योगश्च करणं विष्णुः सर्वं विष्णुमयं जगत्। तिथिर्चण्डीस्तथा वारो नक्षत्रं चण्डीमेव च योगश्च करणं चण्डी सर्वं चण्डीमयं जगत्। अद्य पूर्वोच्चारित एवं ग्रहगुणविशेषणविशिष्टायां शुभपुण्यतिथौ सर्व अरिष्टशान्त्यर्थं मनचित्त एकाग्र्यार्थं प्रकरान्ते कर्मणि निर्विघ्नता सिद्ध्यर्थं शान्तिमन्त्रपाठे विनियोगः। अपने कुल देवता का, इष्ट देवता का, सदगुरुदेव भगवान का, माता पिता का स्मरण करके प्रणाम करें। ओम द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि सुशान्तिर्भवतु। मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथिदेवो भव। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः। पुण्यं पुण्याहं दीर्घमायुरस्तु। आरम्भकाले क्षेमं कल्याणम् आरोग्यम् ऐश्वर्यं निर्विघ्नेन सहं शुभं भवतु। निर्विघ्नमस्तु। मन में महागणपति का स्मरण करें। ओम वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा कार्यं मे सिद्धिमायातु प्रसन्ने त्वयि धातरि विघ्नानि नाशमायान्तु सर्वाणि सुरनायक विश्वेशं माधवं धुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गंगा भवानीं मनकर्णिकां सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोस्तुते। 11 बार प्रणाम कीजिए। लक्ष्मी नारायणाभ्यां नमः। उमा महेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। शचि पुरंदराभ्यां नमः। माता पितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। कर्म प्रधान श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी राजराजेश्वरी भगवती दुर्गा देव्यै नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः।
हाथ में जल रखिए, उसमें अक्षत रखिए। ओम विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे विष्णुपदे श्रीश्वेतवाराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथमचरणे भारतवर्षे भरतखण्डे जम्बूद्वीपे दण्डकारण्ये देशे श्रीमद्गोदावर्याः उत्तरे तीरेताभ्यां दक्षिणे तीरे शालिवाहनजगे बौद्धावतारे रामक्षेत्रे रामास्मिन् वर्तमाने षष्टिसंवत्सराणां मध्ये विश्वावसु नाम संवत्सरे रवि दक्षिणायने हेमंत ऋतौ कार्तिकमासे शुक्ले पक्षे चतुर्दश्यां पुण्येतौ वासराः भौमवासरे अश्विनी दिवस नक्षत्रे वज्रयोगे सिद्धियोगे गरजकरणे मीनस्थिते मेषस्थिते वर्तमाने चंद्रे तुलास्थिते श्रीसूर्ये कर्कस्थिते देवराजगुरौ एवं ग्रहगुणविशेषण विशिष्टायां शुभपुण्यतिथौ गोत्रोच्चारः। अपने अपने गोत्र का उच्चारण करें, अपने अपने नाम का उच्चारण करें, परिवार के सभी सदस्यों का उच्चारण करें। बोलना है अखिल कुटुंब कुटुंब परिवार परिवार सहित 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 यजमानो यजमानो अहम अहम मम मम आत्मनः आत्मना श्रुति स्मृति श्रुति स्मृति पुराणोक्त पुराणोक्त पुण्यफल पुण्यफल प्राप्त्यर्थम प्राप्त्यर्थम श्री महाकाली श्री महाकाली महालक्ष्मी महालक्ष्मी महासरस्वती महासरस्वती स्वरूपिणी स्वरूपिणी पराम्बा पराम्बा भगवती भगवती महादुर्गा महादुर्गा प्रसादेन प्रसादेन इच्छित इक्षित मनकामना मनकामना सिद्ध्यर्थम सिद्ध्यर्थम भौमाश्विनी भौमाश्विनी महायोग महायोग उपरि उपरि देवी देवी अथर्व अथर्व शीर्षस्य शीर्षस्य एकादश एकादश पाठ पाठ श्रद्धा श्रद्धा भक्ति भक्ति शुद्ध शुद्ध अंतःकरण अंतःकरण पूर्वक पूर्वक अहम अहम करिष्ये। करिष्ये। जल छोड़ दीजिए, फिर से एक बार जल लेकर छोड़ना है। तत्रादौ निर्विघ्नता सिद्ध्यर्थम आदौ गणपति स्मरणाधिकं करिष्ये। हाथ जोड़कर फिर से एक बार महागणपति का मन में स्मरण करें। ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमयानि गर्भधमा त्वमजासि गर्भधम् श्वेतांगं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः स्फुरनरतिलकं रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशाब्जाभयवरदं चन्द्रमौलिन्द्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं भूर्वा स्वः सिद्धिबुद्धिसहित श्रीमन्महामंगलमूर्ति गणेशाय नमः। महागणपतये नमः। ध्यायामि प्रार्थना पूर्वकं नमस्करोमि। निर्विघ्नं कुरु सरस्वती पूजनम। जिस पुस्तक से हम पाठ करेंगे उस पुस्तक का पूजन करना है, हल्दी कुमकुम अक्षत पुष्प चढ़ाना है, जो भी उपलब्ध द्रव्य है उनसे पूजन करें, भोग लगाएं। ओम भूर्भुवः स्वाहा सरस्वत्यै नमः। पावकानः सरस्वती बाजेभिर्बाजिनीवती चज्ञं पष्टुधिया वसुः भूर्भुवः स्वाहा सरस्वत्यै नमः। पुस्तक सरस्वत्यै नमः। ध्यायामि लं पृथिव्यात्मकं गन्धं परिकल्पयामि, हम आकाशात्मकं पुष्पं परिकल्पयामि, यं वायव्यात्मकं धूपं परिकल्पयामि, रं तेजात्मकं दीपं परिकल्पयामि, वम अमृतात्मकं नैवेद्यं परिकल्पयामि, सं सोमात्मकं नैवेद्यं परिकल्पयामि, छत्रचामरमुकरमुकुटपादुकाः परिकल्पयामि। ओम नमः पिशाचनिकरङ्किनि त्रिशूलखड्गहस्ते सिंहारूढे एहि एहि आगच्छ आगच्छ इमां पूजां गृह्ण गृह्ण स्वाहा भूर्वा स्वाहा सरस्वत्यै नमः। प्रार्थना पूर्वकं नमस्करोमि। पाठ का आरंभ करेंगे।
ओम। सबसे पहले भगवती का ध्यान करेंगे। श्री महाकाली, महालक्ष्मी, महासरस्वती स्वरूपिणी महादुर्गा चंडिका देवी का मन में ध्यान करें। ओम विद्युत्तामसमप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिः करवालकेटविलसद्धस्ताभिरासेवितां हस्तैश्चक्रगदासिखेटविशिखांश्चापं गुणन्तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। पूर्वा स्वाहा श्री महाकाली, महालक्ष्मी, महासरस्वती स्वरूपिणी राजराजेश्वरी पराम्बा महादुर्गा देव्यै नमः। ध्यायामि प्रार्थनापूर्वकं नमस्करोमि। अथ पाठारम्भः। ओम सर्वे वै देवा देवीमुपतस्तुः काशी त्वं महादेवीति सा ब्रवीत्। अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च शून्यं च अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं च तिर्यक् अहम रुद्रेभिर्वसुभिश्चरामि अहमादित्यैर्विश्वदेवैः अहमित्रावरुणा उभौ विवर्मि अहमिन्द्राग्नि अहमश्विना उभौ अहं सोमं त्वष्टारं पूषणं भगं ददामि अहं विष्णुरुक्रमं ब्रह्माणमुत प्रजापतिं ददामि अहं ददामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्रे संगमनी वसूनां चिकेतुषी प्रथमा यज्ञियानाम् अहं सुवे पितरमस्य मूर्धन्ममयो निरप्स्वन्तः समुद्रे य एवं वेद स दैवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मतां तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुरान् नाशयित्र्यै नमः। देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेशमूर्जन्ध्वानाधिनुर्वागस्मानुपसुष्टुदयितु कालरात्रिं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं सरस्वतीमदितिं दक्षदुहितरं नमामः पावनां शिवां महालक्ष्मी च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात्। अदितिर्ह्यजनिष्टदक्षया दुहिता तव तान् देवा अन्वजायन्त भद्रा अमृतबन्धवः कामो योनिः कमला वज्रपाणिर्गुहाः सा मातरिष्वाभ्रमिन्द्रः पुनर्गुहा सकला मायया च पुरुच्चैषा विश्वमातादिविद्यों येषात्मशक्तिः येषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा येषा श्रीमहाविद्या य एवं वेद स शोकं तरति। नमस्ते अस्तु भगवति मातरस्मान् पाहि सर्वतः सैषाष्टौ वसवः सैषैकादशरुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवाः सोमपा असोमपाश्च सैषा याब्धाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः सैषा सत्वरजस्तमांसि सैषा ब्रह्म विष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्रज्योतिंषि कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां वियदीकारसंयुक्तं वीतिहोत्रसमन्वितम् अर्धेन्दुरसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यते शुद्धचेतसः ज्ञायन्ति परमानन्दमया ज्ञानां गुराशयः वाङ्माया ब्रह्मसूस्तस्मात् षष्ठं वक्त्रसमन्वितं सूर्यो वामश्रोत्रबिन्दुः संयुक्तष्टा तृतीयकः नारायणेन सम्मिश्रो वायुश्चाधरयुक्ततः विच्चेन वर्णकोवर्णस्यान्महदानन्ददायकः हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तगां त्रिनेत्रां रक्तवसनां भक्तगामधुगां भजे। नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्षन्नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जननन्नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्ते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अज्ञेयानन्ता लक्षा जैकानैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरन्नास्ति सैषा दुर्गा प्रकीर्तिता तान् दुर्गान् दुर्गमान् देवीन् दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम्। ओम सर्वे वै देवा देवीमुपतस्तुः काशी त्वं महादेवीति सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च शून्यं च अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं च तिर्यक् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैर्विश्वदेवैः अहमित्रावरुणा उभौ विवर्मि अहमिन्द्राग्नि अहमश्विना उभौ अहं सोमं तुष्टारं भूषणं भगं ददामि अहं विष्णुवरुक्रम ब्रह्माणमुद प्रजापतिं ददामि
अहं ददामित्रविणं हविष्मते सुप्राव्य यजमानाय सुन्वते अहं राष्ट्रे सङ्गमनीवसूनां चिकितुषी प्रथमा यज्ञियानाम् अहं सुवे पितरमस्य मूर्धन् मम योनिरप्स्वन्तः समुद्रे य एवं वेद स दैवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततन्नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्पदां तामग्निवर्णान्तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुरान् नाशयति नमः देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेषु मूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतु कालरात्रिं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं सरस्वतीमदितिं दक्षधुहितरन्नमामः पावनां शिवां महालक्ष्मी च विद्महे सर्वशक्ते च धीमहि तन्नो देवी प्रचोदयात् अदितिर्ह्यजनिष्टदक्षया दुहिता तव तान् देवा अन्वजायन्त भद्रा अमृतबन्धवः कामो योनिः कमला वज्रपाणिर्गुहाः सा मातरिश्वाभ्रमिन्द्रः पुनर्गुहा सकला मायया च पुरुच्चैषा विश्वमातादिविद्यों एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद स शोकं तरति नमस्ते अस्तु भगवति मातरस्मान् पाहि सर्वतः सैषाष्टौ वसवः सैषैकादशरुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवाः सोमपाश्च सैषा यातुधाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः सैषा सत्वरजस्तमांसि सैषा ब्रह्म विष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्रज्योतींषि कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां व्यदीकारसंयुक्तं वीतिहोत्रसमन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानां गुराशयः वाङ्माया ब्रह्मसूस्तस्मात् षष्ठं वक्त्रसमन्वितं सूर्यो वामश्रोत्रबिन्दुस्संयुक्तष्टा तृतीयकः नारायणेन सम्मिश्रो वायुष्टाधरयुक्ततः विच्चेन वर्णकोरणस्यान् महदानन्ददायकः हृत्पुण्डरीकमध्यस्थां भ्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तगां त्रिनेत्रां रक्तवसनां भक्तकामधुगां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्या स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यन्नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जननन्नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अज्ञेयानन्ता लक्षा जैकानैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरन्नास्ति सैषा दुर्गा प्रकीर्तिता तान् दुर्गान् दुर्गमान् देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम् ॐ सर्वे वै देवा देवीमुपतस्तुः काशी त्वं महादेवीति सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं च तिर्यक्चाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुदविश्वदेवैः अहमित्रावृणा उभो विवर्मि अहमिन्द्राग्नि अहमश्विना भो अहं सोमं त्वष्टारम्भूषणं ब्रह्माणमुत प्रजापतिं ददामि अहं ददामि द्रविणं हविष्मते सुप्राव्य यजमानाय सुन्वते अहं राष्ट्रे सङ्गमनी वसूनां चिकितुषी प्रथमा यज्ञानाम् अहं सुवे पितरमस्य मूर्धन् मम योनिरप्स्वन्तः समुद्रे य एवं वेद स दैवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततन्नमः नमः प्रवृत्ते भद्रायै नियता प्रणतास्मदां तामग्निवर्णान्तपसाज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुरान् नाशयत्रेते नमः देवीं वाचमजरयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेषु मूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतु कालरात्रिं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं सरस्वतीमदितिं दक्षधुहितरन्नमामः पावनां शिवां महालक्ष्मी च विद्महे सर्वशक्ते च धीमहि तन्नो देवी प्रचोदयात् अदितिर्ह्यजनिष्टदक्षया दुहिता तव तान् देवा अन्वजायन्त भद्रा अमृतोन्धवः कामो योनिः कमला वज्रपाणिर्गुहा हसा मातरिश्वाभ्रमिन्द्रः पुनर्गुहा सकला च मायया पुरुच्चैषा विश्वमातादिविद्यो येषात्मशक्तिः येषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा येषा श्रीमहाविद्या य एवं वेद स शोकं तरति नमस्ते अस्तु भगवति मातरस्मान् पाहि सर्वतः सैषाष्टौ वसवः सैषैकादशरुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवाः सोमपाश्च सैषा यातुधानासुरा रक्षांसि पिशाचा यक्षाः सिद्धाः सैषा सत्वरजस्तमांसि सैषा ब्रह्मविष्णुरूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्रज्योतींषि कलाकाष्ठादिकाररूपिणी तामहं प्रणौमि नित्यम्
पापापहारिणीं देवीं मुक्तिमुक्तिप्रदायिनीं अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां वेदीकारसंयुक्तं वीतिहोत्रसमन्वितम् अर्धेन्दुरचितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यते शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानां गुराशयः वाङ्माया ब्रह्मसूस्तस्मात् षष्ठं वक्त्रसमन्वितं सूर्यो वामश्रोत्रबिन्दुः संयुक्तष्टा तृतीयकः नारायणेन सम्मिश्रो वायुष्टाधरयुक्तः विच्चेन्न वर्णकोरणस्यान्महदानन्ददायकः हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकां मधुगां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्या स्वरूपं ब्रह्मादजयन्ति तस्मादुच्यते अज्ञेया यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यन्नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जनन्नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अज्ञेयानन्ता लक्षाजैका नैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्या परतरन्नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतुहं संसारार्णवतारिणीम् ओम सर्वे वै देवा देवीमुपतस्तुः काशी त्वं महादेवीति सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च शून्यं च अहमानन्दानानन्दो अहं विज्ञानाविज्ञानी अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वञ्चरीर्यक्षाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैर्विश्वदेवैः अहमित्रावरुणा उभौ विवर्मि अहमिन्द्राग्नि अहमश्विना उभौ अहं सोमं तुष्टारं भूषणं भगं ददामि अहं विष्णुवरुक्रमं ब्रह्माणवत प्रजापतिं ददामि अहं ददामि द्रविणं विश्वते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्रीयसङ्गमनि वसूनां चिकितुषी प्रथमा यज्ञानाम् अहं सुवेपि धर्मस्य मूर्धन्मम यो निरप्स्वन्तः समुद्रे य एवं वेद स दैवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणतास्पदां तामग्निवर्णान्तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुरान् नाशयित्रे नमः देवीं वाचमचरयन्त देवास्तां विश्वरूपा पशवो वदन्ति सा नो मन्द्रेशमूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुदयितु कालरात्रिं ब्रह्मसुदां वैष्णवीं स्कन्दमातरं सरस्वतीमदितिं दक्षदुहितरन्नमामः पावनां शिवा महालक्ष्मी विद्महे सर्वशक्ति च धीमहि तन्नो देवी प्रचोदयात् अतिथिर्यजनिष्ठदक्षया दुहिता तव तान् देवा अन्वजायन्त भद्रा अमृतबन्धवः कामो योनिः कमलावज्रपाणिर्गुहा हसामातरिश्वा भ्रमिन्द्रः पुनर्गुहा सकला माया च पुरुषेषा विश्वमातादिविद्योम् एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद स शोकं तरति नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्वतः सैषाष्टौ वसवः सैषेकाशरुद्राः सैषा द्वादशादित्याः सैषा विश्वेदेवा सोमपाश्च सैषा यादुदानासुरा रक्षांसि पिशाचा यक्षाः सिद्धाः सैषा सत्वरजस्तमांसि सैषा ब्रह्म विष्णुरूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्रज्योतिंषी कलाकाष्ठादिकालरूपिणी तामहं प्रणोमीत्यम् पापापहारिणीं देवीं मुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां यदीकारसंयुक्तं वीत्योत्रसमन्वितम् अर्धेन्दुरचितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यते शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानां गुराशयः वाङ्माया ब्रह्मसूस्तस्मात् षष्ठं वक्त्रसमन्वितं सूर्यो वामश्रोत्रबिन्दुः संयुक्तष्टा तृतीयकः नारायणेन सम्मिश्रो वायुश्चाधरयुक्तः विच्चेन्न वर्णकोरणस्यान्महदानन्ददायकः हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकां मधुगां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्या स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्यान्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यन्नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जनन्नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अज्ञेयानन्ता लक्षाजैकान्यकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरन्नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतुहं संसारार्णवतारिणीम् ओम सर्वे वै देवा देवीमुपतस्तुः काशी त्वं महादेवीति सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च शून्यं च अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वञ्चतीर्यक्षाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैर्विश्वदेवैः अहमित्रावरुणा उभौ बिभर्मि अहमिन्द्राग्नि अहमश्विना उभौ ओम सोमं तुष्टारं भूषणं भगं ददामि अहं विष्णुवरुक्रमं ब्रह्माणवत प्रजापतिं ददामि अहं ददामि द्रविणं विश्वते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्रीयसङ्गमनि वसूनां चिकितुषी प्रथमा यज्ञानाम्
अहं सुवेवितरमस्य मूर्धन् मम योनिरप्सुन्तः समुद्रे य एवं वेद स दैवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नेता प्रणदास्पदां तामग्निवर्णान्तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुरान् नाशयित्र्येते नमः देवीं वाचमचर्यन्त देवास्तां विश्वरूपा पशवो वदन्ति सा नो मन्त्रेषु मूर्च्छन्दुहानाधीनुर्वागस्मानुपतिष्ठतयतु कालरात्रिं ब्रह्मसुदां वैष्णवीं स्कन्दमातरं सरस्वतीमतिं दक्षदितरन् नमामः पावनां शिवां महालक्ष्मी च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् अदितिर्ह्यजनिष्ठदक्षया दुहितातव तान् देव अन्वजायन्त भद्रां बन्धवः कामयोनिः कमला वज्रपाणिर्गुहा हसा मातरिश्वा भ्रमिन्द्रः पुनर्गुहा सकला च मायया पुनर्गुहा हसा पुनर्गुहा सकला मायया च पुरुच्चैषा विश्वमातादिविद्यो एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद स शोकं तरति नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्वतः सैषाष्टौ वसवः सैषैकादशरुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवा सोमवाश्च सैषा यातुधानासुरा रक्षांसि पिशाचा यक्षाः सिद्धाः सैषा सत्वरजस्तमांसि सैषा ब्रह्मविष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्रज्योतिंषी कलाकाष्ठादिकालरूपिणी तामहं प्रणोमि नित्यं पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां वियदीकारसंयुक्तं वीतोतमन्वितम् अर्धेन्द्रसुतं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यते शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानाम्बराबुराशयः वाङ्माया ब्रह्मसूस्तस्मात् षष्ठं वक्तसममिदं सूर्यो वामश्रोत्रबिन्दुः तृतीयकः नारायणेन सम्मिश्रो वायुष्ठाधर्यक्तः विच्चेन वर्णकोर्णस्यान् महदानन्ददायकः तत्पुण्डरीकमध्यस्थां प्रातःसूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तगां त्रिनेत्रां रक्तवसनां भक्तगां मृगां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्यान्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्षणोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जननन्नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अज्ञेयानन्ता लक्षा जैकानैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्या परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तान् दुर्गान् दुर्गमान् देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम् ॐ सर्वे वै दैवादेवपतस्तुः काशी त्वं महादेवीति सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तप्रकृतिपुरुषात्मकं जगद शून्यं च शून्यं च अहमानन्दानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतानि अहमखिलं जगत् वेदोऽहं विद्याहम् अजाहमरजाहम् अधश्चोर्ध्वं च अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैर्विश्वदेवैः अमित्रावृणावो विवर्मि अहमिन्द्राग्नि अहमश्विनावो भो अहं सोमं तुष्टानं भूषणं भूषणं भगं ददामि अहं विष्णुवर्मक्रमं ब्रह्माण्डवत् प्रजापतिं ददामि अहं ददामि द्रविणं विश्वदे सुप्राव्ये यजमानाय सुन्वदे अहं राष्ट्रीयसङ्गमनि वसूनाञ्च ऋषि प्रतिमा यज्ञानाम् अहं सुवेद्रमस्य मूर्धन्ममो यो निरप्सन्तः समुद्रे य एवं वेद स दैवीं सम्पदमाप्नोति ते देवा अब्रुवन्नमो देव्यै महादेव्यै शिवायै सदन्नमः नमः प्रकृत्यै भद्रायै निधा प्रणदासदां तामग्निवर्णान्तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषुष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुरान्नाशयित्रे ते नमः देवीं वाचमजनयन्त देवास्तां विश्वरूपा पशवो वदन्ति सा नो मन्त्रेषु मूर्जन्धुहानाधीनुर्भागस्मानुपतिष्ठतयतु कालरात्रिं ब्रह्मसुतां वैष्णवीं स्कन्दमातरं सरस्वतीमतीं दक्षदितं नमामः पावनां शिवां महालक्ष्मी विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् आदितिर्ह्यजनिष्ठदक्षया युधादव तान् देव अन्वजायन्त भद्रामृतबन्धवः कामो योनिः कमला वज्रपाणिर्गुहा हसा मातरिश्वा भ्रमिन्द्रः पुनर्गुहा सकला मायया च पुरुच्चैषा विश्वमातादिविद्योम् एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद स शोकं तरति नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्वतः सैषाष्टौ वसवः सैषैकाशरुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवाः सोमवाश्च सैषा यातु धानासुरा रक्षांसि पिशाचा यक्षाः सिद्धाः सैषा सत्वरजस्तमांसि सैषा ब्रह्मविष्णुरूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्रज्योतिंषि कलाकाष्ठादिकालरूपिणी तामहं प्रणोमि नित्यं पापापहारिणीं देवीं मुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां वियदीकारसंयुक्तं वीत्योत्रसमन्वितम् अर्धेन्द्रसुतं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यते शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशयः वाङ्माया ब्रह्मसूस्तस्मात् षष्ठमुक्तसममिदं सूर्यवामश्रोत्रबिन्दुसंयुक्तष्ठा तृतीयकः नारायणेन सम्मिश्रो वायुष्ठादर्युक्तः विच्चेन वर्णकुर्णस्यान् महदानन्ददायकः हृत्पुण्डरीकमध्यस्थां प्रातःसूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तगां त्रिनेत्रां रक्तवसनां भक्तगां मृगां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्या स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्यान्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्षणोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जननं नोपलभ्यते तस्मादुच्यते
अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अज्ञेया अनन्ता रक्षादैकानेकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्या परतरन्नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम् ॐ सर्वे वै देवा देवीमुपतस्तुः काशी त्वं महादेवीति अहम् ॐ सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगतः शून्यं च शून्यं च अहमानन्दानानन्दो अहं विज्ञानाविज्ञानी अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं तृतीर्यक्चाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यरुद्रविश्वदेवैः अहमित्रावरुणः विर्मि अहमिन्द्राग्नि अहमिश्विनावभौ अहं सोमं तुष्टारं भूषणं भगं ददामि अहं विष्णुमुरुक्रमं ब्रह्माणमुत प्रजापतिं ददामि अहं ददामि द्रविणं विश्वदे सुप्राप्य यजमानाय सुन्वते अहं राष्ट्रीयसङ्गमनि वसूनां चिकीर्षे प्रथमा यज्ञानाम् अहं सूर्यपि धर्मस्य मूर्धन् मम योनिरप्स्वन्तः समुद्रे य एवं वेद स दैवीं सम्पदमाप्नोति ते देवा अब्रुवन्नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै नेता प्रदास्पदां तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलजुष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुरान्नाशयित्रे नमः देवीं वाचमजनयन्त देवास्तां विश्वरूपा पशवो वदन्ति तनो मन्त्रेशमूर्जन्धुहाना धेनुर्वागस्मानुपसुष्टुदयतु कालरात्रिं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं सरस्वतीमदितं दक्षदुतिरन्नमामः पावनां शिवां महालक्ष्मीं च विद्महे सर्वशक्तिश्च धीमहि तन्नो देवी प्रचोदयात् अदितिर्ह्यनिष्टदक्षयाद्वितादव तान् देवा अन्वजायन्त भद्रा अमृतबन्धवः कामो योनिः कमलावज्रपाणिर्गुहा हसामातरेश्वा प्रमिन्द्रा पुनर्गुहा सकलामाया च पुरुच्चैषा विश्वमातादिविद्यों येषात्मशक्तिः येषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा येषा श्रीमहाविद्या य एवं वेद स शोकं तरति नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्वदा सैषाष्टौ वसवः सैषे काशरुद्राः सैषा द्वजादित्याः सैषा विश्वदेवा सोमपाश्च सैषा याध्वानासुरारक्षांसि पिशाचा यक्षाः सिद्धाः सैषा सतुरजस्तमांसि सैषा ब्रह्मविष्णुरूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्रज्योतिंषि कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणीं देवी मुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरणां शिवदां शिवाम् वियधिकारसंयुक्तं विद्युहोत्रसमन्वितम् अर्धेन्द्रततं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यथेष्टुदशेतसः ध्यायन्ति परमानन्दमया ज्ञानं पुराशया वाङ्मया ब्रह्मसूस्तस्मात् षष्ठं वक्तसंविदं सूर्यो वामश्रुतबिन्दुसंयुक्तश्चातुर्दीयकः नारायणेन सम्मिश्रो वायुश्चातुर्युक्तः विच्चेर्नवारणपूर्णस्यान्महदानन्ददायकः हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशां कुशधरां सौम्यां वरदाभयहस्तकां त्रिणेतरां रक्तवसनां भक्तकां मधुगां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्या स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्यान्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या रक्षन्नोपलक्ष्यते तस्मादुच्यते लक्ष्या यस्या जननं नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अज्ञेयानन्ता लक्षादैकानेकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्या परतरन्नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम् ॐ सर्वे वै देवा देवीमुपतस्तुः काशी त्वं महादेवीति अहं सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च शून्यं च अहमानन्दानानन्दो अहं विज्ञानाविज्ञानी अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं तृतीर्यक्चाहम् अमृतरेभिर्वसुभिश्चरामि अहमादित्यैर्वृषभदेवैः अहमित्रावृणावभौ विवर्मि अहमिन्द्राग्नि अहमश्विनावभौ अहं सोमं तुष्टारं भूषणं भगं ददामि अहं विष्णुमुरक्रमं ब्रह्माणमुत प्रजापतिं ददामि अहं ददामि द्रविणं हविष्पदे सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्रीयसङ्गमनि वसूनां चिकितुषि प्रथमा यज्ञानाम् अहं सुवेपि धर्मस्य मूर्धन्मम योनिरत्वन्तः समुद्रे य एवं वेद स दैवीं सम्पदमाप्नोति ते देवा अब्रुवन्नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै नियता प्रणता सदा तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलजुष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुरान्नाशयित्रे नमः देवीं वाच मजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सानो मन्द्रेशम् ऊर्जन्वहाना धेनुर्वागस्मानुपसुष्टुदयतु कालरात्रिं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं सरस्वतीमदितिं दक्षदितिरन्नमामः पावनां शिवां महालक्ष्मी च विद्महे सर्वशक्ति च धीमहि तन्नो देवी प्रचोदयात् आदित्यर्ह्यजनिष्टदक्षयाद्विजातव तान् देवा अन्वजायन्त भद्रामृतबन्धवः कामो योनिः कमलावज्रपाणिर्गुहा हसामातरिश्वा भ्रमिन्द्रः पुनर्गुहा सकलामाया च पुरुच्चैषा विश्वमातादिविद्यों येषात्मशक्तिः येषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा येषा श्रीमहाविद्याया एवं वेद स शोकन्तरति नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्वतः सैषाष्टौ वसवः सैषे कालचरुद्राः सैषा द्वादशादित्याः सैषा विश्वदेवाः सोमपाश्च
सैषा यातुधानासुरा रक्षांसि पिशाचा यक्षाः सिद्धाः सैषा सत्प्रजस्तमांसि सैषा ब्रह्मविष्णुरूपिणी सैषा प्रजापतिर्नमः सैषा ग्रहनक्षत्रज्योतिंषि कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणीं देवीं मुक्तिमुक्तिप्रदायिनीम् अनन्तां विषयां शुद्धां शरण्यां शिवदां शिवां व्यधिकारसंयुक्तं वीतिहोत्रतमन्वितम् अर्धेन्द्रचितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यते शुद्धचेतसा ध्यायन्ति परमानन्दमया ज्ञानां पुराशयः वाङ्माया ब्रह्मसूस्तस्मात् षष्ठं वक्प्रथमन्विदं सूर्यो वामश्रोत्रबिन्दुः तृतीयकः नारायणेन सम्मिश्रो वायुश्चातुर्यक्तः विच्चेन वर्णपूर्णस्यान्महदानन्ददायकः तत्पुण्डरीकमध्यस्थां प्रातःसूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकामदुगां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्या स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्यान्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या रक्षन्नोपलक्ष्यते तस्मादुच्यते अलक्षा यस्या जननन्नोपलब्धि तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अज्ञेयानन्ता लक्षा एकानेकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्या परतरं नास्ति शेषा दुर्गा प्रकीर्तिदातां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतुहं संसारार्णवतारिणीम् ओम सर्वे वै देवा देवीमुपतस्तुः काशी त्वं महादेवीति सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च शून्यं च अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहं विद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं तृतीर्यक्षाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुत विश्वदेवैः अहमितावृणावुभो विवर्मि अहमिन्द्राग्नि अहमश्विनावुभौ अहं सोमं तुष्टारं भूषणं भगं ददामि अहं विष्णुवरक्रमब्रह्माणं मुत प्रजापतिं ददामि अहं ददामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्रे सङ्गमनि वसूनां चिकितुषि प्रथमा यज्ञियानाम् अहं सुवेभिधर्मस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे य एवं वेदा स दैवीं सम्पदमाप्नोति ते देव अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः प्रकृते भद्रायै निताप्रणदास्पदां तामग्निवर्णान्तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुरान् नाशयित्रे नमः देवीं वाचमचरयन्त देवास्तां विश्वरूपा पशवो वदन्ति वदन्ति सा नो मन्द्रेषु ऊर्जं दुहाना धेनुर्वागस्मानुपसुष्टुतैतु कालरात्रिं ब्रह्मसुधां वैष्णवीं स्कन्दमातरं सरस्वतीं दक्षदुतरं नमामः पावनां शिवां महालक्ष्मीं विद्महे सर्वशक्तिः धीमहि तन्नो देवी प्रचोदयात् अदितिर्य जनिष्ठदक्षया दुहिता तव तान् देव अन्वजायन्त भद्रामृतबन्धवः कामो योनिः कमलावजरपाणिर्गुहाः सा मातरिश्वाभ्रमिन्द्राः पुनर्गुहाः सकला मायया च पुरुच्चैषा विश्वमातादिविद्योम् एषा आत्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद स श्लोकन्तरति नमस्ते अस्तु भगवति मातरस्मान् पाहि सर्वतः सैषाष्टौ वसवः सैषैकाशरुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवाः सोमवाष्ट सैषा यातुधानासुरा रक्षांसि पिशाचा यक्षाः सिद्धाः सैषा सतुरजस्तमांसि सैषा ब्रह्मविष्णुतरुरूपिणी सैषा प्रजापतीन्द्रपनवः सैषा ग्रहनक्षत्रज्योतिंषी कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणीं देवीं मुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां हिरण्यां शिवतां शिवां व्यधिकारसंयुक्तं वीतिहोत्रतमन्वितम् अर्धेन्द्रचितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यते शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानां पुराशयः वाङ्माया ब्रह्मसूस्तस्मात् षष्ठं वक्त्रतमन्विदं सूर्यो वामश्रोत्रबिन्दुः तृतीयकः नारायणेन सम्मिश्रो वायुश्चातुर्युक्तः विच्चेन वर्णपूर्णस्यान्मदानन्ददायकः तत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकामुदगां भये नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्या स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्षन्नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जननन्नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अज्ञेयानन्ता लक्षा एकानेकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तान् दुर्गान् दुर्गमान् देवीं दुराचारविघातिनीं नमामि भवभीतुहं संसारार्णवतारिणीम् ओम सर्वे वै देव्या देवीमुपतस्तुः काशी त्वं महादेवीति सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च शून्यं च अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहं विद्याहम् अजाहमनजाहम् अतश्चोर्ध्वन्यतीर्यक्षहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुत विश्वदेवैः अमित्रावृणावुभो विवर्मि अमिन्द्राग्नि अहमश्विनावुभौ अहं सोमं तुष्टारं भूषणं भगं ददामि अहं विष्णुवरक्रमं ब्रह्माणमुत प्रजापतिं ददामि अहं ददामि द्रविणं हविष्मते सुप्राप्ये यजमानाय सुन्वते अहं राष्ट्रे सङ्गमनि वसूनां चिकितुषि प्रथमा यज्ञियानाम्
अहं सुवेब्धरमस्य मूर्धन्मो मम योनिरस्वन्तः समुद्रे य एवं वेद स दैवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः हृदयभरायै तावदास्पदां तामग्निवर्णान्तवसा ज्वलन्तीं वैरोचनीं कर्मफलेषु शिष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुरान्नाशयित्रे ते नमः देवीं वाचमजनयन्त देवास्तां विश्वरूपा पशवो वदन्ति सा नो मन्द्रेषु मूर्जन्धुहाना धेनुर्भागस्मादुपसुष्टुतैः कालरात्रिं ब्रह्मसुधां वैष्णवीं स्कन्दमातरम् सरस्वती मुदितिं दक्षिण नमः पावनां शिवां महालक्ष्मी विद्महे सर्वशक्तिः धीमहि तन्नो देवी प्रचोदयात् आदित्यर्ह्यजनिष्ठलक्षाधितादव तान् देव अनुजायन्त भद्रामृतबन्धवः कामो योनिः कमलावज्रपाणिर्गुहाः सा मातरिश्वा ब्रह्मीन्द्रः पुनर्गुहाः सकला मायया च पुरुषेषा विश्वमातादिबुद्ध्यो एषा आत्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद स शोकं तरति नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्वतः सैषाष्टौ वसवः सैषैकाचरुद्राः सैषा द्वादशादित्याः सैषा विश्वेदेवा सोमवा असोमवाश्च सैषा यातु धानासुरारक्षांसि पिशाचा यक्षाः सिद्धाः सैषा सत्वरजस्तमांसि सैषा ब्रह्मविष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्रज्योतिंषी कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणीं देवीं मुक्तिमुक्तिप्रदायिनीम् अनन्तां शुद्धां शरण्यां शिवदां शिवां विदीकारसंयुक्तं वीतिहोत्रसमन्वितम् अर्धेन्द्रचितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्मयते शुद्धशीतः ध्यायन्ति परमानन्दमया ज्ञानं पुराशयः वाङ्माया ब्रह्मसूस्तस्मात् षष्ठमुक्तसमन्वितं सूर्यवामश्रुतबिन्दुसंयुक्तष्टा तृतीयकः नारायणेन मिश्रो वायुश्चातरयुक्तः वित्तेन वर्णगुणस्यान् महदानन्दायकः हृत्पुण्डरीकमध्यस्थां भ्रातसूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां भक्तवसनां भक्तकामदुगां भजे नमामि त्वां महादेवीं भयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अनन्ता तज्ञेया यस्यान्तरलभ्यते तस्मादुच्यते अनन्ता यस्या लक्षणोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जननोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अज्ञेयानन्ता लक्षाजैकानेकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरन्नास्ति सैषा दुर्गा प्रकीर्तिता तान् दुर्गां दुर्गमान् देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम् 11वां पाठ है। ॐ सर्वे वै देवा देवीमुपतस्तुः काशी त्वं महादेवीति सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च शून्यं च अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं च तिर्यक्चाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुतविश्वदेवैः अहमित्रावरुणा उभौ विवर्मि अहमिन्द्राग्नि अहमश्विना उभौ अहं सोमं त्वष्टारं पूषणं भगं ददामि अहं विष्णुमुरुक्रमं ब्रह्माणमुत प्रजापतिं ददामि अहं ददामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्रे सङ्गमनीयसूनां चिकितुषी प्रथमा यज्ञियानाम् अहं सुवे पितरमस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे य एवं वेद स दैवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रवृत्यै भद्रायै नियता प्रदास्पदां तामग्निवर्णान्तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुरान्नाशयित्रे ते नमः देवीं वाचमजनयन्त देवास्तां विश्वरूपा पशवो वदन्ति सा नो मन्द्रेशमूर्जन् दुहाना धेनुर्वागस्मानुपसुष्टुतैतु कालरात्रीं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं सरस्वतीमुदितिं दक्षधुतरन् नमामः पावनां शिवां महालक्ष्मी च विद्महे सर्वशक्ति च धीमहि तन्नो देवी प्रचोदयात् अदितिर्ह्यजनिष्ठदक्षा दुहिता तव तान् देवा अन्वजायन्त भद्रा अमृतबन्धवः कामो योनिः कमला वज्रपाणिर्गुहाः सा मातरिश्वा भ्रमिन्द्रः पुनर्गुहा सकला मायया च पुरुच्चैषा विश्वमातादिविद्योम् एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद स शोकं धरति नमस्ते अस्तु भगवति मातरस्मान् पाहि सर्वतः सैषाष्टौ वसवः सैषैकादशरुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवाः सोमवा असोमवाश्च सैषा यातु धानासुरा असुरारक्षांसि पिशाचा यक्षाः सिद्धाः
सैषा सत्वरजस्तमांसि सैषा ब्रह्म विष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्रज्योतिंषि कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणीं देवीं मुक्तिमुक्तिप्रदायिनीम् अनन्तां विषयां शुद्धां शरण्यां शिवदां शिवां वियदीकारसंयुक्तं वीतिहोत्रतमन्वितम् अर्धेन्दुरचितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशयः वाङ्माया ब्रह्मसूस्तस्मात् षष्ठं वक्त्रसमन्वितं सूर्यो वामश्रोत्रबिन्दुः संयुक्तिष्ठा तृतीयकः नारायणेन सम्मिश्रो वायुश्चाधर्युक्तः विच्चेन वर्णपूर्णस्यान्महदानन्ददायकः हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकां मधुगां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्या स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्षन्नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जननन्नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अज्ञेयानन्ता लक्षा एकानेकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरन्नास्ति सैषा दुर्गा प्रकीर्तिता तान् दुर्गान् दुर्गमान् देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम् इदमथर्वशीर्षं यो दीते स पञ्चाथर्वशीर्षजपफलमाप्नोति इदमथर्वशीर्षमज्ञात्वा योर्चां स्थापयति शतलक्षं जप्त्वापि सोर्चां सिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुरश्चर्या विधिस्मृतः दशवारं पठेद्यस्तु सद्यः पापैः प्रमुच्यते महादुर्गाणि तरति महादेव्याः प्रसादतः सायमधीयानो दिवसकृतं पापन्नाशयति रात्रधीयानो रात्रिकृतं पापन्नाशयति सायं प्रातःप्रयुञ्जानो अपापो भवति निशीथे तुरीयसन्ध्यायां जप्त्वा वाक्सिद्धिर्भवति नूतनायां प्रतिमायां जप्त्वा देवतासान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमाश्विन्यां महादेवी सन्निधौ जप्त्वा महामृत्युन्दरति स महामृत्युन्दरति य एवं वेद इत्युपनिषत् ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 सुशांतिर्भवतु श्री दुर्गार्पणमस्तु। किए हुए पाठ में अगर कुछ भूल हुई होगी तो क्षमा याचना करेंगे, भगवती की प्रार्थना करेंगे। ओम अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वरी आवाहनं न जानामि तवार्चनं पूजां चैव न जानामि क्षमस्व परमेश्वरी मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे कामेश्वरी जगन्मात सच्चिदानन्दविग्रहे गृहाणार्चामि मां प्रीत्या प्रसीद परमेश्वरी गुह्याद् गुह्यगोप्त्री त्वं गृहाणात् स्मत्कृतं जपं सिद्धिर्भवतु मे देवी तत्प्रसादात् सुरेश्वरी। हाथ में जल रखेंगे। अनेन यत्कृतो प्रधान संकल्पानुसारेण एकादशवारं भौमाश्विनी महायोगे उपरि श्री भगवती प्रीत्यर्थं कृत देवी अथर्वशीर्ष एकादश पाठस्य कर्मणः श्री भगवती महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी राजराजेश्वरी महादुर्गा देवता प्रियंतां नमो। जल छोड़ दीजिए। तत्सत् श्री जगदम्बार्पणमस्तु। यस्य स्मृत्या च नामोक्त्या तपोयज्ञक्रियादिषु यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतं। श्री दुर्गायै नमः, श्री दुर्गायै नमः, श्री दुर्गायै नमः। आसन के नीचे जल छोड़कर 3 बार माथे पे लगा लीजिए। इंद्र का स्मरण कीजिए। ओम शुक्राय नमः, शुक्राय नमः, शुक्राय नमः।